श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। सूतसर्वार्थतत्त्वज्ञसर्ववेदान्तपारगा येन चाराधितः सद्यः श्रीमद्वेङ्कटनायकः। भवत्यभीष्टसर्वार्थप्रतस्तद्ब्रूहि नो मुने इति पृष्टस्तदा सूतो ध्यात्वा स्वात्मनि तत्क्षणात् उवाच पुरुषार्दूलान् श्रूयतामिति वै मुनिः। अस्ति किञ्चिन्महद्गोप्यं भगवत्प्रीतिकारकम् पुरा शेषेण कथितं कपिलाय महात्मने। नाम्नामष्टशतं पुण्यं पवित्रं पापनाशनम् आदाय हेमपद्मानि स्वर्णदी सम्भवानि च। ब्रह्मादिपूर्वमभ्यर्च्य श्रीमद्वेङ्कटनायकम् अष्टोत्तरशतैर्दिव्यैर्नामभिर्मुनिपूजितैः स्वाभीष्टं लब्धवान् ब्रह्मा सर्वलोकपितामहः। भवद्भिरभिपद्मैश्च समर्च्यस्तैश्च नामभिः तेषां शेषनगाधीशमनसोल्लासकारिणा। नाम्नामष्टशतं वक्ष्ये वेङ्कटाद्रिनिवासिनः। आयुरारोग्यदं पुंसां धनधान्यसुखप्रदं ज्ञानप्रदं विशेषेण महदैश्वर्यकारकम् अर्चकेन्नामभिर्दिव्यैर्वेङ्कटेशपदाङ्कितैः। नाम्नामष्टशतं स्याश्च ऋषिर्ब्रह्मा प्रकीर्तितः छन्दोनुष्टुप् तथा देवो वेङ्कटेश उदाहृतः। नीलको क्षीरसम्भूतो बीजमित्युच्यते बुधैः श्रीनिवासस्तथा शक्तिर्हृदयं वेङ्कटाधिपः। विनियोगस्तथाभीष्टसिद्ध्यर्थे च निगद्यते। ॐ नमो वेङ्कटेशाय शेषाद्रिनिलयाय च वृषदृग्गोचरायाय विष्णवे सततं नमः। सतञ्जनगिरीशाय वृषाद्रिपतये नमः। मेरुपुत्रगिरीशाय सरस्वाभितटीजुषे कुमाराकल्पसेव्याय वज्रदिग्विषयाय च सुवर्चलासुतन्यस्य सैनापत्यभराय च रामाय पद्मनाभाय सदा वायुस्तुताय च त्यक्तवैकुण्ठलोकाय गिरिकुञ्जविहारिणे हरिचन्दनगोत्रेन्द्रस्वामिने सततं नमः। शङ्कराजन्यनेत्राब्जविषगाय नमो नमः। वसूपरिचरत्रात्रे कृष्णाय सततं नमः। अब्धिकन्या परिष्वक्तवक्षसे वेङ्कटाय च सनकादिमहायोगिपूजिताय नमो नमः। देवजित्प्रमुखानन्ददैत्यसङ्घप्रणाशिने श्वेतद्वीपवसन्मुक्तपूजिताङ्घ्रियुगाय च शेषपर्वतरूपत्वप्रकाशनपराय च सानुस्थापिततार्क्ष्याय तार्क्ष्याचलनिवासिने मायागूढविमानाय गरुडस्कन्धवासिने अनन्तशिरसे नित्यमनन्ताक्षाय ते नमः। अनन्तचरणायात श्रीशैलनिलयाय च दामोदराय ते नित्यं नीलमेघनिभाय च ब्रह्मादिदेव दुर्दर्श विश्वरूपाय ते नमः। वैकुण्ठागतसद्धेव विमानान्तर्गताय च अगस्त्याभ्यर्चिताशेषजनदृग्गोचराय च वासुदेवाय हरये तीर्थपञ्चकवासिने वामदेवप्रियाय च जनकेष्टप्रदाय च मार्कण्डेयमहातीर्थजातपुण्यप्रदाय च वाक्पतिब्रह्मदात्रे च चन्द्रलावण्यदायिने नारायणनगेशाय ब्रह्मगुप्तोत्सवाय च शङ्खचक्रवरानं नरसत्करतराय च ध्रुवन्मृगपदासक्तविग्रहाय नमो नमः। केशवाय नमो नित्यं नित्ययौवनमूर्तये अर्थितार्थप्रदात्रे च विश्वतीर्थाघहारिणे तीर्थस्वामि सरस्नाथजनाभीष्टप्रदायिने कुबारधारिकावासस्कन्धाभीष्टप्रदाय च जानुदग्रसमुद्भूतपोत्रिणे कूर्ममूर्तये किन्नरद्वन्द्वशापान्तप्रदात्रे विभवे नमः। वैखानसमुनिश्रेष्ठपूजिताय नमो नमः। सिंहाचलनिवासाय श्रीमन्नारायणाय च सद्भक्तनीलकण्ठार्च नृसिंहाय नमो नमः। कुमुदाक्षगणश्रेष्ठसेनापत्यप्रदाय च दुर्मेधः प्राणहर्त्रे च श्रीधराय नमो नमः। क्षत्रियान्तकरामाय मत्स्यरूपाय ते नमः। पाण्डवारिप्रहर्त्रे च श्रीकराय नमो नमः। उपत्यकाप्रदेशस्थशङ्करध्यातमूर्तये
रुक्माब्जसरसीकूललक्ष्मीकृततपस्विने लसल्लक्ष्मीकराम्भोजदत्तकल्हारकस्रजे शालग्रामनिवासागशुकदृग्गोचराय च नारायणार्थिताशेषजनदृग्विषगाग च मृगयारसिकायाथ वृषभासुरहारिणे अञ्जनागोत्रपदगे वृषभाचलवासिने अञ्जनासुतदात्रे च बाधवीयाघहारिणे प्रियङ्गुप्रियभक्षाय श्वेतकोलवराय च नीलधेरुपयोधारासेकदेहोद्भवाय च शङ्करप्रियमित्राय चोळपुत्रप्रियाय च सुधर्मिणी सुचैतन्यप्रदात्रे मधुघातिने कृष्णाख्यविप्रवेदान्तदेशिकत्वप्रदाय च वराहाचलनाथाय बलभद्राय ते नमः त्रिविक्रमाय महते हृषीकेशाय ते नमः अच्युताय नमो नित्यम् नीलाद्रिनिलयाय च नमः क्षीराब्दिनाथाय वैकुण्ठाचलवासिने मुकुन्दाय नमो नित्यमनन्ताय नमो नमः विरिञ्चाभ्यर्थितानीतसौम्यरूपाय ते नमः सुवर्णमुखरीस्नातमनुजाभीष्टदायिने हलागुरजगत्तीर्थसमस्तफलदायिने गोविन्दाय नमो नित्यम् श्रीनिवासाय ते नमः अष्टोत्तरशतम् नाम्नाम् चतुर्थ्या नमसान्विताम् यः पठेच्छृणुगान् नित्यम् श्रद्धाभक्तिसमन्वितः तस्य श्रीवेङ्कटेशस्तु प्रसन्नो भवति ध्रुवम् अर्चनायाम् विशेषेण ग्राह्यमष्टोत्तरम् शतम् वेङ्कटेशाभिधेयैर्यो वेङ्कटाद्रिनिवासिनम् अर्चकेन्नामभिस्तस्य फलम् मुक्तिर्न संशयः गोपनीयमिदम् स्तोत्रम् सर्वेषाम् न प्रकाशयेत् श्रद्धाभक्तियुजामेव दापगेन्नाम सङ्ग्रहम् इति शेषेण कथितम् कपिलाय महात्मने कपिलाख्यमहायोगिसकाशात्तु मया श्रुतम् तदुक्तम् भवतामद्य सद्यः प्रीतिकरम् हरेः श्रीवेङ्कटाद्रिनिलयः कमलाकामुकः पुमान् अभङ्गुरविभूतिर्नस्तरङ्गयतु मङ्गलम्।